ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सर्वेभ्यो नमो नमः। मम नाम सौम्यसरिता महाराणा। अहं केन्द्रीयसंस्कृतविश्वविद्यालय श्रीरणिपुरिपरिसरस्य शिक्षाशास्त्री प्रथमवर्षस्य छात्रा अस्मि। मम अनुक्रमाङ्कः भवति 370। मम पत्रं भवति प्रथमपत्रम् अर्थात् दर्शनसमाजशास्त्रयोः परिप्रेक्ष्यशिक्षा। अस्य चतुर्थनीतिमध्ये मम विषयः भवति भारतीयसंविधाने शिक्षा। भारतीयसंविधाने शिक्षानीतिनिर्धारकः प्रमुखाधारा बहवः सन्ति। ता अर्धनिर्दिष्टाः सन्ति। भारतीयसंविधानस्य विशेषता: भारतीयसंविधानः सुविस्तृतः अस्ति। भारतं प्रभुत्वसम्पन्नं राज्यम् अस्ति। समाजवादी राज्यम् अस्ति। गणतान्त्रिकराज्यम् अथवा लोकतान्त्रिकं। क्लिष्टं मृदु च। संसदीयसाधनप्रणालयः। संशोधनात्मक सरकारः। शक्तिसम्पन्नकेन्द्रं। समतायाः अधिकारः। स्वतन्त्रतायाः अधिकारः। शोषणविरोधः अधिकारः। धार्मिकस्वतन्त्रतायाः अधिकारः। सांस्कृतिक तथा च शिक्षाविषयक अधिकारः। संवैधानिक उपचारणम् अधिकारः। न्यायाधारितं राज्यं तथा च बन्धुत्वस्य भावना, व्यक्तेः गरिमया संरक्षणं, राष्ट्रस्य एकता अखण्डता निर्माति। वाञ्छितवर्गाणां कृते विशेषप्रावधानम्। अल्पसंख्यकानां संरक्षणं। राजनीतिनिर्देशकतत्त्वानि। पञ्चायतीराज्यं संस्था। अनुसूचितजातिजनजातीनां कृते विशेषप्रावधानं। राष्ट्रीयभाषाणाम् अन्यभाषाणां च विकासः। आपत्कालीनं प्रावधानं। संविधानस्य प्रस्तावना। तत्र प्रस्तावनामहत्त्वं संक्षेपेण उपस्थाप्यते। यथा संविधाने प्रस्तावना प्रेरणायाः स्रोतांशी सन्ति। प्रस्तावना संविधानस्य पञ्चिका अस्ति। प्रस्तावना भारतीयसमाजयोः उद्देश्यानि स्पष्टयति। प्रस्तावना राज्यस्य स्वरूपं दर्शयति। प्रस्तावना संविधानस्य व्याख्यानं सहायका अस्ति। प्रस्तावना सूचयति यत् भारतीयसंविधानस्य निर्मिता कदा कृतवन्तः। भारतीयराज्यस्य प्रकृति मूलाधारश्च: सम्पूर्णे प्रभुत्वसम्पन्नराज्यं, समाजवादीराज्यं, पन्थनिरपेक्षराज्यं, लोकतान्त्रिकराज्यं, गणतान्त्रिकराज्यं, न्यायः इति उक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्।